श्री स्वामी समर्थ अथर्ववेदोक्त वल्गा सूक्तम्। यं ते चक्रुरामे पात्रे यं चक्रुमिश्रधान्ये आमे मांसे कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यं ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः सेनायां यं चक्रुरीश्वायुधे दुन्दुभौ कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते कृत्यं कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः पुरुषास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम्। अपथेनाजभारेण तां पथेत प्रहिण्मसि अधीरो मर्याधिरेभ्यः समजभाराचित्या यश्चकार न शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया। यं ते चक्रुरामे पात्रे यं चक्रुमिश्रधान्ये आमे मांसे कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः सेनायां यं चक्रुरीश्वायुधे दुन्दुभौ कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते कृत्यं कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः पुरुषास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम्। अपथेनाजभारेण तां पथेत प्रहिण्मसि अधीरो मर्याधिरेभ्यः समजभाराचित्या यश्चकार न शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया। यं ते चक्रुरामे पात्रे यं चक्रुमिश्रधान्ये आमे मांसे कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्। यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यं यं चक्रुः पुनः प्रतिहरामि ताम्।
यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिण्मसि अधीरो मर्याधिरेभ्यः समजभाराजित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिण्मसि अधीरो मर्याधिरेभ्यः समजभाराजित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं
पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिण्मसे अधीरो मर्याधिरेभ्यः समजभाराजित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्नि विद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नो शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिण्मसे अधीरो मर्याधिरेभ्यः समजभाराजित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्नि विद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नो शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिण्मसे अधीरो मर्याधिरेभ्यः समजभाराजित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्नि विद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्
यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नो शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिण्मसि अधीरो मर्याधिरेभ्यः समजभाराचित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यां कृतं वलिगीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नो शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिण्मसि अधीरो मर्याधिरेभ्यः समजभाराचित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यां कृतं वलिगीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम्
यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिन्मसे अधीरो मर्याधिरेभ्यः समजभाराचित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः कृक्वा कवचे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्मूलायां वलङ्गं वानराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुतदुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सभायां या चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः सेनायां यां चक्रुरीश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते कृत्यां कृपे वदधु श्मशाने वानि च रक्नुः सध्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यां ते चक्रुः पुरुषास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथेनाजभारेण तां पथेत प्रहिन्मसे अधीरो मर्याधिरेभ्यः समजभाराचित्या यश्चकार शशाक कर्तुशस्त्रे पदमङ्गूरिं चकार भद्रमस्मभ्यं भगो भमगवदभयः कृत्यं कृतं वल्गीनं मूलीनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निविद्यत्वस्तया।